विष्णो वीर्याणि को वा कथयतु धरणे कश्चरेणोन्मिमीते यस्यैवाङ्घ्रित्रयेण त्रिजगदभिमितं मोदते पूर्णसम्पत् योऽसौ विश्वानि धत्ते प्रियमिह परमं धाम तस्याभियायां त्वद्भक्ता यत्र माजन्ति अमृतरसमरन्दस्य यत्र प्रवाहः आज्ञाया शेषकर्त्रे प्रतिनिमिषनवीनाय भक्त्रे विभूतेः भक्तात्मा विष्णवे यः प्रदिशति हविरादीनि यज्ञार्चनादो कृष्णाद्यं जन्म यो वा महदिह महतो वर्णये सोऽयमेव प्रीतः पूर्णो यशोभिः परितमभिसरेत् प्राप्यमन्ते पदन्ते हे सोतारः कवीन्द्राः तमिह खलु यथा चेतयद्वे तथैव व्यक्तं वेदस्य सारं प्रणुवत जननोपात्तलीलाकथाभिः जानन्तश्चास्य नामान् अखिलसुखकराणीति सङ्कीर्तयध्वम् हे विष्णो कीर्तनादैः तव खलु महतस्त्वबोधं भजेयम् विष्णो कर्माणि सम्पश्यत मनसि सदायै सधर्मान् भग्नान् आनीन्द्रस्येष भृत्यः प्रियसख इव च व्यातनोक्षेमकारी वीक्षन्ते योगसिद्धाः परपदमनिशं यस्य सम्यक् प्रकाशम् विप्रेन्द्रा जागरूकाः कृतबहुनुतयो यच्च निर्भासयन्ते नो जातो जायमानोऽपि च समधिगतस्मन्महिम्नोऽवसानम् देवं श्रेयांसि विद्वान् प्रतिमुहुरपि ते नाम शंसामि विष्णु तं त्वां संस्तौमि नानाविधनुति वचन तस्य लोकत्रयस्यापि ऊर्ध्वं विभ्राजमाने विरचितवसतिं तत्र वैकुण्ठलोके आपसृष्ट्यादिजन्याः प्रथममयि विभो गर्भदेशे ददुस्त्वां यत्र त्रय्येव जीवां जलशयन हरे सङ्गता ऐक्यमापन् तस्याजस्य प्रभोते विनिहितमभवत् पद्ममेकं हि नाभौ दिक्पत्रं यत्किलाहुः कनकधरणिभृत्कर्णिकं लोकरूपम् हे लोकान् विष्णुरेतद् भुवनमजनयत्तन्न जानीत यूयम् युष्माकं हन्तरस्थं किमपि तदपरं विद्यते विष्णुरूपम् निहारप्रत्यमाया परिवृतमनसो मोहिता नामरूपैः प्राणप्रीत्यैकतृप्ताश्च रथमकपरा हन्तनेच्छा मुकुन्दे मोर्नामश्नां पदानां वहति खलु सहस्राणि सम्पूर्य विश्वम् तत्प्रोत्क्रम्यापि तिष्ठन् परिमितविवरे भासि चित्तान्तरेऽपि भूतं भव्यं च सर्वं परपुरुष भवान् किञ्च देहेन्द्रियादीः स्वाविष्टोऽप्युद्गतत्वादम् अमृतसुकरसं चानुभुङ्क्षे त्वमेव यस्तु त्रैलोक्यरूपं ददमपि च ततो निर्गतोऽनन्तशुद्धः नानात्मा वर्तसे त्वं तव खलु महिमा सोऽपि तावान् किमन्यत् शोकस्ते भागयेवाखिल भुवनतया दृश्यते त्रंशकल्पम् भूयिष्ठं सान्द्रमोदात्मकं
उपरि ततो भाति तस्मै नमस्ते अव्यक्तं ते स्वरूपं दुरधिगमतमं श्रुतस्तु शुद्धैकसत्त्वं व्यक्तं चाप्येतदेव स्फुटममृतसारं साम्भोधिकल्लोलतुल्यम् सर्वोत्कृष्टामभीष्टां तदिह गुणरसेनैव चित्तं हरन्ति मूर्तिं ते संशयेऽहं पवनपुरपते पाहि मां कृष्णरोगात् मूर्तिं ते संशयेऽहम्।